오 잠깐만 할게요. 옴 भूर्भुवः स्वदेवरेव भुवः पृथिवीदेव यजति आसादयादिहम् ॐ अग्नये नमः आह्वयामि स्थापयामि ध्यायामि पूजयामि यगच्छास्यादि गन्धगतपुष्पाणि धूपदीप नैवेद्यं पञ्चघृतं समर्पयामि पञ्चघृतं समर्पयामि ॐ यन्मण्डलमदि तिगरं विशालं रत्ना प्रमन्दे प्रमनादिरूपं दारिद्र्यदुःख क्षयकारणं च पुनातुमन्ता सवितुर्वरेण्यं जनमण्डलं दे गणेषु पूजितं विप्रैस्तुतं मा नवमुक्तिकुविदम् तं देवदेवं प्रणमामि भर्गं पुनातु मन्ता सवितुर्वरेण्यं पुनातु मन्ता सवितुर्वरेण्यं जनमण्डलं वेदविदो प्रगीतं जयदोगिनं योगपथानुगम्यं तत्सर्ववेदं प्रणमामि दिव्यं पुनातु मन्त्रवरेण्यं Mãe, me olha lá.